Radhe Radhe, I'm Taman Sai, and now I'm gonna sing Vishnu Sahasranamam. ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्य पारिसद्य परस्सतं विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मणदे वासिष्ठाय नमो नमः अभिकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्चान्तनवं पुनरेवाप्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्त प्राप्य निर्माणवा शुभम् को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तु जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यं च यजमानस्तमेव च अनादितरं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवं येष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेत् अर्चे नरः सदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययपितः इतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तदा देवो भगवान् देवकीसुतः अमुतां शुद्धवो बीजं शक्तेर्देवकीनन्दनः त्रिसामा हृदयं तस्य स्यान्तर्देविनी उच्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां श्रुतवो भानुरिति बीजं देवकी नन्दन स्रष्टेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकं साङ्गदन्वा गदाधरीत्यस्त्रं रताङ्गपाणिरक्षोभेति नेत्रं त्रिसामः सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकालेति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानं क्षीरोदन वृत्तदेशेषु मुनिविरसत्सैकते मौक्तिकानां माला क्लुप्तासनस्तस्फटिकमणिनिभ मौक्तिकैर्मण्डिताङ्गाः शुभ्रैरभ्रैरदभ्रैरुपरिपिरिचितैर्मुक्तपीयूषवर्षैः आनन्देन पुनीयादरिनलिन गदा शङ्खपाणिर्मुकुन्दः भुः पादौ यस्य नाभिर्वियदसरणे चन्द्रसूर्यौ च नेत्रे कर्णावासशिरोद्यो मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरकगगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सं
श्रीवत्साङ्कं कौस्तुभोभाषिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे शशङ्खचक्रं सकीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलक्षोभि कौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याम मायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये हरिः ॐ विश्वं विष्णुर्वसत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम्येत प्रधानपुरुषेश्वरः नारसिंहः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्तानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महस्वनः अनादिनो दाता विधाता धातुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोमर प्रभुः विश्वकर्मा मनुस्त्वष्टस्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतिस्तककुप्तामा पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञाकृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेता प्रजाभवः संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः विशाखपिरमेयात्मा सर्वयोगविनुश्रुतः वसुर्वसुमना सत्या सम्मात्म समितः समः अमोघ पुण्डरीकाक्ष विश्वकर्मा विशाकृतिः रुद्रो बहुसुरा बभ्रूष योनिचिश्रवाः अमृत शाश्वतस्तानुर्वरारोहो महत्तपाः सर्वक सर्वविद्वानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकादक्ष सुरादक्षो धर्मादक्ष कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंश चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाजः अनगो वियोजेत विश्वयोनि पुनर्वसुः उपेन्द्रो वामन प्रांशूर अमोघ सुचरुचितः अतीन्द्र संग्रह सर्गोदितात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य श्रीमान् अमेयात्ममहादिरक् महेश्वासो महीभर्त श्रीनिवास सतां गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदां पतिः मरीषर्द मनोहंस सुपन्नो भुजगोत्तमः हिरण्यनाभसुतपात् पद्मनाभ प्रजापतिः अमृत्यु सर्वदिक्सिंह सन्दात सन्निमात् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मसुरारिः गुरुतमो दाम सच्च सच्च पराक्रमः निमिषो निमिष शग्वि वाचस्पतिरुदारधि अग्रनिर्ग्रामने श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष आवर्तनोन्वृतात्मा संवर्त संप्रमर्दनः असंवर्तको वह्निर् अनिलोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वभुग् विभुः सत्कर्ता सत्कृत साधु जह्नु नारायणो नरः अशङ्केयो प्रमेयात्मा विशिष्ट शिष्यकुच्युचिः सिद्धार्था सिद्धि संकल्प सिद्धि साधनः विशाही विशुभो विष्णुर्विषपर्वा विशोधनः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः शुभजोद्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूप बृहद्रूप सिपिविष्टप्रकाशिनः ओजस्तेजो द्युतिधर प्रकाशात्म प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रचन्द्रां सूर्भास्करद्युतिः अमृतांशुद्भवो भानु शशिबिन्दुसुरेश्वरः औषधं जगदस्येतु सत्यधर्म पराक्रमः भूतभव्यभवन्नाथ पवन पावनोन्नलः कामः कामकुद्गान्तः काम प्रदा प्रभुः निगादिकुज्जिगावर्तो नैकमायो महासनः अदृशो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टे स सिकण्डीन विशो वृषः क्रोधः क्रोधकुत्कर्ता विश्वबाहुर्महीधरः
अच्युत प्रतित प्राण प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमर्त प्रतिष्ठितः स्कन्द स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेव बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तार शूरसौर्यजनेश्वरः अनुकूलस्तथा पद्मी पद्मविवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभट् महर्दि वृद्धो रुद्धात्मा महाक्षो गरुडध्वजः अतुलो शरभो भीमा समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समृत्युञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभोगो वेगवानमितासनः उद्भवक्षोभनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गहः व्यवसाय व्यवस्थान संस्थानस्थानुदोद्भवः परर्दि परमस्पष्ट तुष्ट पुष्ट सुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयोन्नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणद प्रणवप्रदुः हिरण्यगर्भो शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुसुदर्शनः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावनस्तानु प्रमाणं बीजमव्ययम् अर्धोनर्धो महाकोशो महोभोगो महोदनः अनिर्भिन्नस्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमक्षामसमीहनः यज्ञ इज्जो महेश्च क्रतुसत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृतः सुमुखः सूक्ष्मः सुघोषः सुगतः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वसो व्यापी नैकात्मनैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो दिनेश्वरः धर्मकृद्धर्मी सदसच्चरमक्षरम् अविज्ञातसहस्रांशु विधाता कृतलक्षणः गभिस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवो हृत्कुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूता बुद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोम तपः सोम पुरजित् पुरुषोत्तमः विनयोजय सत्यसन्धो दासारः शाश्वतां पतिः जीवो विनेता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोन्दधिस्योऽन्तकः अजो महाः स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दा सच्चिदन्वत्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्थितसाध्यक्षो महाशृङ्गकृतान्तकत् महावराह गोविन्द सुशेषनकनकाङ्गदी गुह्यो गभीरगहनो गुप्तशक्रगदाधरः वेदस्वाङ्गोजितकृष्णो दृढशङ्कोषणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशु दारुणो दविनप्रदः दिवस्पृक्सर्पदिग्व्यासो वाचस्पतिनो निजः त्रिसामः निर्वाणं वेशं विशक् संन्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गदान्तिदशष्ट कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता विष्णुभक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेपक्षेमकुच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीसः श्रीनिवासः श्रीनिधिः श्रीभावनः श्रीधरः श्रीकरश्रेयः श्रीमान् लोकत्रयाश्रयः सूक्ष्मस्वङ्गसतानन्दो नन्दिर्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतक्षक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशिनः अच्छिष्मानचित्तकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरद प्रद्युम्नो मितविक्रमः कालनेमि निहावीरः सौरिः सूरजनेश्वरः तिलोकात्मा त्रिलोकेश केशवः केशिः हरिः कामदेवः कामपाला कामी कान्तकृतागमः अनिर्देशो पुर्विष्णुर्वीर्योऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेज महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतस्तोत्रनप्रियः पूर्णा प्रयता पुण्या पुण्यकीर्तिरनामयः मनोजवस्तीर्धकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेव सर्वासुनलयो नलः दर्पः दर्पदो
तृप्तो दुर्धरोतापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिर्शताननः एको नैकस्य वः किम् एतत् पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सवर्णवर्णो हेमाङ्गो पराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यगतशीलशलाशलः अमानी मानदो मन्यो लोकस्वामिति लोकदृक् सुमेधमेधजोधन्या सत्यमेधदराधरः तेजो विशोधितधरः सर्वशाश्वभूताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः Radhe Radhe Taman. What happened? शुभांगो लोकशारङ्गः स्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतघर्मा कृतागमः उद्भवः सुन्दरः सुन्दररत्ननाभः सुलोचनः अर्को व्याजसनी शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाहृदो महाकर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दः पर्जन्यपावनोन्निलः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः सिद्धः चतुर्जिच्चतुर्तापनः निग्रोधोदुम्बरो सत्ता चाणूराद्रिशूदनः सहस्राक्षी सप्तजिह्वा सत्तैध सप्तवाहनः अमूर्तिरनकोचिन्त्यो वैकल्पयनासनः अनुबृहत्कृशस्तुलो गुणनिर्गुणो महान् अद्युतस्वद्युतस्वास्य प्रागुंसो वंशवर्धनः राधे राधे Radhe Radhe Kanna. Again, awesome. I know you, I mean, this was no surprise to me. One thing is I cannot take credit for Taman's recital because the minute he knew we are going to do Vishnu Sahasranamam, he was always ahead of the class and he learnt it on his own. So that is incredible and amazing, Taman. Just keep it up. I think he has finished the entire Vishnu Sahasranamam, right? In fact, he asked me, Auntie, can I say the whole thing? I said, let's keep it to what we learned, what the rest of the class learned this year. So you can finish the recital next year, Taman. Okay. Again, an amazing student, very talented, wonderful artist, and always has so much of information to share. I like the interest in Taman's interest in the spiritual learning. Like, he wants to know. Even in fact, he kept asking me for meanings. So at least for Taman's sake, I should start learning the meaning and teach the kids at least with some meaning. So he was always very interested in knowing the meaning for Vishnu Sahasranamam. Come on, let us pray to Guruji that we have an opportunity to learn Vishnu Sahasranamam with the meanings. Okay, good job, Kanna. Keep it up. Do you have your mother or somebody to you want to say something? She wants to say something. Thank you, Vidya madam and Malti madam. Thank you so much. I appreciate your time and make him teach and correct all while reciting Vishnu Sahasranamam. You have made so many corrections and I'm really proud of him to learn. And he was, as you said, he used to ask me the meaning, what exactly the sloka is. And I couldn't explain him. I used to ask him to go and ask your teachers. Maybe he might have asked you in this class. But thanks a lot. And you people, even though this is pandemic time, you people have taken really a great effort in teaching all these kids through Zoom. I appreciate and thank all the teachers who are there in Gopakutiram. And Radhe Radhe. Thank you, Mom. Taman, always he's a star student. Like Vidyaji said, I always have a hope. The way he asks, the way he has interest,
he will take the torch to the next generation. That's the hope I have on him. Whatever like we seed him on his, he will carry, and then he will be the kind of a lead for the next generation. He will definitely teach the next generation, all these slokas and all our spiritual things. That's what I'm kind of envisioning Taman in that. And keep it up, Taman. Like we are very fortunate to like teach Taman. Sometimes when he asks questions, he attends so many things, and then he comes and then he asks some questions. Sometimes like I'll be like struggle to like answer him back, because I don't want to give some wrong answer. Something comes in my mind, I want to verify the Bhagavatam or like something Ramuji said, and then I want to reply back to him. So he has such an interest, like even like Ramayana class, it won't go quiet in batch 5 at all. They will ask questions. If I can cover the entire chapter in some other class, but in batch 5 I had to take 2 classes to explain, and I really enjoy that interaction with the students, their curiosity. And I know you parents are like very religious, and then you take the children also in the path. And our humble pranams to you too, and your family too. I request Rajesh ji to say a few words about the Taman's recital today. Radhe Radhe. Wow, that was really wonderful, Taman. I think from the words that Vidyaji and Malti ji said, and from your recital, I can understand that you are one of the advanced students in this class, definitely, and your passion shows it all. And two things that are when you are reciting a mantra or a sloka, for it to have a profound effect on the person who's reciting, pronunciation and knowing the meaning and doing that. So you are on the right path. Your pronunciation is like spot on. You're taking all the effort to do the best pronunciation, and I can see that you're yearning, you're like eager to know the meaning, which is very good, which is hard to find at this age. And that is good that you want to know the meaning. So those two things will definitely have a profound effect on whichever mantra and sloka that you are chanting. So keep it up. So your performance all in all was like I would compare it to the well-oiled sports car. Okay, like you start from first gear, second gear, and then 20-30 verses into the recital, you are going in full gear. So which is very nice to see, and also looking forward to hear the full recital from you like very soon. And also I think I remember spending some time with you last year during the Gopakutiram classes when you were doing the drama. We were doing some couple of sessions with Maniji for drama practice, those dialogues, and I noticed you and I think even Shivam Hegde, the previous participant, you are all very enthusiastic in telling the dialogues, and you are trying it with all the expressions, and so much interest in it. Very, very, very happy to see that. And this is again to you, Taman, certificate of completion to Taman Sai Arapalli for the successful completion of Gopakutiram program 2020-2021. Signed by our Sri Ramanujam ji. Congratulations again, and all prayers to our Guru Maharaj and to the Lord to bless you with the best in your career, in your studies, extracurricular activities, everything for the upcoming school year, and